ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी। विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ఓం నమో భగవతే వాసుదేవాయ. ఓం శ్రీకృష్ణాయ పరబ్రహ్మణే నమః. అథ శ్రీమన్నారాయణీయం ప్రథమం దశకం. సాంద్రానందావబోధాత్మకమనుపమితం కాలదేశావధిభ్యాం నిర్ముక్తం నిత్యముక్తం నిగమశతసహస్రేణ నిర్భాస్యమానం అస్పష్టం దృష్టమాత్రే పునరురు పురుషార్థాత్మకం బ్రహ్మతత్వం తత్తావద్భాతి సాక్షాత్ గురుపవనపురే అంతభాగ్యం జనానాం. एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वय्यत्तत्पराभ्यामपरिकलतो निर्मलन्तेन तावत् भूतैर्भूतेन्द्रियैस्तेव पुरितिभौष श्रूयते व्यासवाक्यम् तत्सच्चत्पाद्य तच्छादित परसुखचिद्गर्भ निर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मानो निष्कलत्वं सकल इति वचस्तत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिम विभवा कुण्ठ वैकुण्ठरूपं तत्ते प्रत्यग्रधाराधरललितकला यावली केलिकारं लावण्यस्सैकसारं सुकृतिजनदुषां पूर्णपुण्यावतारं लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथा कष्टाते सृष्टि चेष्टा बहुतर भव केदावः जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नो चेज्जिह्वा कथं वा मधुरतरमिदं तद्वपुश्चिद्रसाद्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां भूदिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्थान् कामानजस्रम् वितरति परमानंद सांद्रांगतिं च इत्थन्निशेषलभ्यो निरवधिकफल पारिजातो हरे त्वं क्षुद्रं तं चक्रवाटे ध्रुवमभिलषति व्यर्थमर्तिव्रजोऽयं कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्तव विशेषात् ऐश्वर्याधीशते ने जगति परजने स्वात्मनोऽपीश्वरस्त्वं तैर्यच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः पञ्चात्मा रामये वेतलतुलगुणगणाधारशौरे नमस्ते ऐश्वर्यं शङ्करादेश्वर विनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिल विदसि न क्वापि ते सङ्गवार्ता
तद्वातागारवासिन्मुरहर भगवच्छब्दमुख्याश्रयोऽसि। अथ श्रीमन्नारायणीये भगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं द्वितीयं दशकं भगवद्रूपवर्णनं भगवद्भक्त्युत्पत्त्यादिवर्णनं च। सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि पालान्तरं कारुण्याकुलनेत्रमार्द्र असितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् तद्रोपौवनमाल्यहारपटल श्रीवत्सद्रिप्रं भजे। केयूराङ्गदकङ्कणोत्मममारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं तद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवने न कस्य कुतुकम् उष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टमच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयाद चापलबल चापल्यवार्तोदभूत् लक्ष्मी सावकरामणीयकहृते व्येयं परेशस्तिरेत्यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते एतद्यानुगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा एवं भूतमनोज्ञता नवसुधा निःछन्दसन्दोहनम् तद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् सद्य प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयात् पुरुषोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लब्धा रमावल्लभा निष्कामन्यतः स्वधर्मचरणं यत्कर्मयोगाभिधम् तद्दूरेत्यपलय्यदोपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्तया तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अध्यायासकराणि कर्मपटलान्याश्चर्य नित्यन्मलाः भूते भक्तिपते तवाप्युचितता मायान्ति किं तावता क्लिष्ट्वा तर्कपते परं तव वपुर्ब्रह्माख्यमन्ये पुनः चित्तार्धत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः तद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे तत्पदप्रेम प्रौढिरसार्द्रता श्रुततरं वातालयाधीश्वरा इति श्रीमन्नारायणीये श्रीमद्भगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ तृतीयं दशकम् अथ श्रीमन्नारायणीयं तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः
स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवा रसाभरा भरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दयां भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन विवस्यामि व्यजने कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृता मदीयक्लेशो गप्रशमन दशा नाम कियति न के लोकेऽस्मिन्न न शमये शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोजस्मरणविरजो नारदमुखाः चरन्तीश स्वैरं सततपरिनिर्भातपरचित्प सदानन्दाद्वैतप्रसर परिमग्नः किमपरम् भवद्भक्तिस्पीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौ घन्नकुल हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव तव वचनं नैगमवचः भवेन्मिथ्यारत्या पुरुषवचन प्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिल परितापप्रशमनी पुनश्चान्ते स्वान्ते विमल परिबोधोदय मिलन् महानन्दाद्वैतं दिशति किमत प्रार्थ्यमपरम् विधूय क्लाशान्मे कुरु चरणयुग्मन् धृतरसं भवत्क्षेत्र प्राप्तो करमपि च ते पूजन विधौ भवन्मूर्त्या लोके नयनमथ ते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूता दिव्यादिप्रसवचलिते मामकहृदि त्वदीयन्तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चद्रो माञ्चो गलित बहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवस्नेहि सोऽहं बहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरद गदभारं प्रशमयन् भवद्भक्तोत्तं संझटिति कुरु मां कंसदमना किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदयात् अहं तावद्धेव प्रहित विविधार्थ प्रलपितः पुरकृप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्ति व्यक्तन्नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना च तृतीयं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयं चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावतीं कल्यदे भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया तव तुष्टिमाप्नुयां ब्रह्मचर्यदृढादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृत्तास्महे भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं तद्वपुस्सुचिर शीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन् मधुरतावृतात्मना सान्द्रमोदर स्वरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समास्वधन रूपिणीं स्थितिं तत्समाधिमयि विश्वनायका आश्रितः पुनरतः परिच्युतौ आरभे मयि च धारणादिकम्
ఇత్తమభ్యసన నిర్భరోల్లసత్తత్పర సుఖ కల్పితోత్సవాః ముక్త భక్త కుల మౌలితంగతాః సంచరేమ శుకనారదాదివత్ తత్సమాధి విజయేతు యః పునర్మంక్షు మోక్ష రసిక క్రమేణ వా యోగ వైశ్యమలినం షడాశ్రయైర్న్యయత్యజ సుషుమ్నయాశనైః లింగదేహమపి సంత్యజన్నతః లీయతే త్వయి పరే నిరాగ్రహः ఊర్ధ్వలోకకుతుకేతమూర్ధతः సార్ధమేవ కరుణైర్నిరీయతే అగ్నివాసరవలక్షపక్షగైరుత్తరాయణ జుషా చ దైవతైః ప్రాపితో రవిపదన్ భవత్పరః మోదవాన్ ధ్రువపదాంతమీయతే ఆస్థితో మహరాలయే యదా శేషవక్త్రదహనోష్మణార్ధ్యతే ఈయతే భవదుపాశ్రయస్తదా వేద సప్పదమతః పురైవ వా తత్ర వా తవ పదేథవా వసన్ ప్రాకృత ప్రళయేతి ముక్తతా స్వేచ్ఛయా ఖలు పురాపి ముచ్యతే సంవిభిద్య జగదండ మోజసా తస్య చక్షితి పయోమయో నిలద్యో కృతి సప్తకావృతీః తద్దదాత్మకతయా విశన్ సుఖీయాతి తే పదమనావృతం విభో ఆర్చిరాదిగతిమీదృశి వ్రజన్ విచ్యుతిన్న భజతే జగత్పతే సచ్చిదాత్మక భగవద్గుణోదయాన్ ఉచ్చరంతమనిలేశ పాహి మాం ఇది శ్రీమన్నారాయణీయే అష్టాంగ యోగ వర్ణనం యోగ సిద్ధి వర్ణనం చేతి చతుర్థం దశకం సమాప్తం. నారాయణాఖిల గురో భగవన్నమస్తే. నారాయణాఖిల గురో భగవన్నమస్తే. అత శ్రీమన్నారాయణీయే పంచమం దశకం విరాట్ పురుషోత్పత్తి దర్శనం. వ్యక్తమిదన్న కించిదభవత్ ప్రాకృత ప్రక్షయే మాయాయాంగుణ సామ్య రుద్ధ వికృతౌ త్వయ్యాగతాయల్లయం నో మృత్యుశ్చ తదామృతం చ సమభూన్నాన్హో నరాత్రే స్థితిః తత్రైకస్త్వమశిష్యతాఖిల పరానంద ప్రకాశాత్మనా కాలః కర్మ గుణాశ్చ జీవ నివహ విశ్వం చ కార్య విభో చిల్లీలారతిమేయుషి త్వయి తదా నిర్లీనతా మాయయుః తేషాన్నైవ వదంత్య సత్వమయి భోః శక్త్యాత్మన తిష్టతాం నో చేత్ కిం గగన ప్రసూన సదృశాం భూయో భవేత్ సంభవః ఏవం చ ద్విపరార్ధ కాల విగతా వీక్షాంసి సృక్షాత్మికా బిభ్రాణే త్వయి చుక్షుభే త్రిభువని భావాయ మాయా స్వయం మాయా తక్కలు కాల శక్తిరఖిలా దృష్టం స్వభావోపి చ ప్రాదుర్భూయ గుణాన్ వికాస విదుతస్తస్యా సహాయ క్రియాం మాయా సన్నిహితో ప్రవిష్ట వపుషా సాక్షీతి గీతో భవాన్ భేదైస్తాం ప్రతిబింబతో వివిషివాన్ జీవోపి నైవాపరః కాలాది ప్రతిబోధితార్థ భవతా సంచోదితా చ స్వయం మాయా సఖలు బుద్ధి తత్వమసృజద్యోసో మహానుచ్యతే తత్రాసౌ త్రిగుణాత్మకోపి చ మహాన్ సత్వప్రధాన స్వయం జీవేస్మిన్ ఖలు నిర్వికల్పమహమిత్యుద్బోధ నిష్పాదకః చక్రేస్మిన్ సవికల్ప బోధకమహం తత్వం మహాన్ కల్వసౌ సంపుష్టం త్రిగుణైస్తమోతి బహుళం విష్ణో భవత్ ప్రేరణాత్ సోహం చ త్రిగుణక్రమా త్రివిధతామాసాద్య వైకారికః భూయస్తైజసతామసావితి భవన్నాద్యేన సత్వాత్మనా దేవానింద్రియమానినో కృతదిశా వాతార్కపాశశ్వినః వంధీంద్రాచ్యుతమిత్రకాన్ విధువిధిశ్రీరుద్ర శారీరకాన్ భూమన్మానస బుద్ధ్యహంకృతిమిలచ్చిత్తాఖ్య వృత్తిన్వితం తచ్చాంతఃకరణ విభో తవ బలాత్ సత్వాంశ ఏవాసృజత్ జాతస్తైజసతో దశేంద్రియగణాస్తత్తామసాంశాత్ పునః తన్మాత్రన్నభసో మరుత్పురపతే శబ్దో జని తద్బలాత్ శబ్దాన్ వ్యోమ తతః సర్జిత విభో సర్షంతతో మారుతం తస్మాద్రూపమతో మహోత్తచరసం తోయం చ గంధం మహీం ఏవం మాధవ పూర్వకలనాదాద్యాద్య
धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्ततेन्द्रियगणा देवाश्च जातः पृथक् नोषे कुर्भुवनाण्ड निर्मितविधो देवैरमीभिस्तदा तन्नानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमून्नाविशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डव्यदाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्बिन्दन्न चतुर्दश जगद्रूपविराडाह्वयम् सहस्रैकरपाद मूर्धनि निवहैर्निःशेष जीवात्मकः निर्भातोऽसि मरुत्पुराधिपसा मान्त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्ति प्रकारवर्णनं नाम षष्ठ पञ्चमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं षष्ठं दशकं विराट् देहस्य जगदात्मतत्त्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीशत पादतलं वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते गुल्पद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमतो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे क्षोणीतलं जगनमम्बुरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणि ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यर्निबद्धवपुषे भगवन्नमस्ते तद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्दा चन्दासि केशघनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि त्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वयुगलौ तव दासिके द्वे लोभत्रपे च भगवन्नदरोत्तरोष्टौ तारागणाश्च दशनाशमनश्च दंष्ट्रा मायाविलासहसितं शसितं समीरः जिह्वा जलं वचनमीश शकुन्तपङ्क्तिः सिद्धादयः स्वरगणा मुखरन्ध्रमग्निः देवा भुजस्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्म ह्यदेव मनः सुधांशु अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्धे शेपः प्रजापतिरसौ वृषणौ च मित्रः शोणीस्थलं मृगगणा पदयोर्नखास्ते अस्त्युष्ट्रसैन्दवमखा गमनन्तु कालः विप्रादिवर्णभवनं वदनाब्जबाहु चारुरुयुग्मचरणं करुणाम्बुदेते संसार चक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगुणो स्थिकुलानि शैलाः नाडः सरित्समुत समुदयस्तरवश्च रोमा जिह्यादिदं वपुरनिर्वचनीयमेष ईदृग्जगन्मपु वपुस्तव कर्म भाजां कर्मावसान समये स्मरणीयमाहुः तस्यान्तरात्म वपुषे विमलात्मने ते वातालयाधिपनमोऽस्ते निरुन्धिरोगा इति श्रीमन्नारायणीये विराट् देहस्य जगन्नात्मवर्णनं नाम षष्ठं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योर्थं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्य जीवात्मकं यो भूस्फीतरजो विकार विकसन्नानासि सृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत् त्वं जगतां पते तपतपे एवं हि वैहायसीं
वाणी मे नमः शिष्यवश्रुतिसुखां कुर्वं स्तपः कुर्मं स्तपः प्रेरणां कोसो मामवदत् पुमानिति जला पूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पत्स्यता दिव्यं वर्षसहस्रमात तपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोह साध्वसमुखा भावास्तु दूरङ्गताः सान्द्रानन्दझरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभु यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावदात् तत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथाविधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमं शमलं वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादन हृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुज सौरभैककुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवं तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाद्यासितं भास्वत्कोटि लसत्किरीटिकटकाध्याकल्पदी प्राकृति श्रीवत्साङ्कितमात कौस्तुभमणिच्छायारुणं कारणं विश्वेशां तव रूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आरुण्वानमुदारमन्दहसितस्कन्दप्रसन्नाननं राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजा मण्डलम् स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संवृत संभ्रमः कमलभूस्तत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्यैव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैत भवत्स्वरूप परमित्याचष्ट तन्त्वां भजे आताम्रे चरणे विनम्रत तं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्ग विधिभिर्बन्धोऽपि सञ्जायते इत्याभाष गिरं प्रतोष नितरां तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाघताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीये अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारणवर्णनं च एवं तावत् प्राकृतप्रक्षान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्तत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानं सोऽयं चतुर्युग सहस्रमितान्यहानि तावन्मिता शरजनिर्भौषो निनाय निद्रात्यसौ त्वयि निलीय समं ससृष्टै नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशं पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषां च परायुषान्तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिं पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य विवर्तते सो तत्रान्तरात्रिजनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासन् दीनावसानेत्थ सरोजयोनिः सुषिप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समयुः तदेव मे कारणवमास विश्वम् तवैव वेशे फणिराजशेषे जलैकशेषे भुवनेश्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलोऽधौ
त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददात सृष्टिम् ततस्त्वदीयादैनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं विलीन निःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानं तदेतदम्बोरुह कुड्मलन्ते कलेबरतो यपते प्रबृढन् बर्हिर्निरीतं परितस्फुरद्भिः स्वधामभिर्दान्तमलं न्यकृन्तत् सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्य धृते सरोजे सपत्वजन्मा विधिरा विरासीत् स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापित पद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वासविष्णो इति प्रलयवर्णनं जगत्सृष्टिप्रकारणं चेति अष्टमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं नवमं दशकं जगत्सृष्टिप्रकारवर्णनं स्थितः सकमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षण कुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजां महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् कयेश कमलोदरे महति निस्सहायो यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः सकलु तालर्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनन्न तु कलेवरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रदीः समाधिबलमाददे भवदनुग्रहैकाग्रही शतेन परिवत्सरै दृढ समाधिबन्धोल्लसत् प्रबोधविषाधीकृतः सकल पद्मिनी संभवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा यचष्ट परितुष्टधीर्भुजग भोग भागाश्रयं किरीटमकुटोल्लसत्कटकहार केयूरयुं मणिस्फुरितमेकलं सुपरिवीत पीताम्बरं कलाय कुसुमप्रभङ्गलतलोल सत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्टादृशोः कुरुष्वदीयामाशु मे भुवन निर्मितो कर्मठाम् इति द्रुहिणवर्णित स्वगुण बृंहिमां पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षतां गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे भवत्व किल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरिमाददा मुदित चेतसां वेदसं शतं कृततपास्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य कलकम्पितं पयसि पंकजं वायुना भवद्बलविजृम्भितः पवनपातसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितो तथावित कृपाभरो गुरुमरुत्पराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणे ये जगत्सृष्टिप्रकारवर्णनं नाम नवमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिभेदवर्णनं वैकुण्ठवर्धितबलोत्थ भवत्प्रसादात् अम्बोजयो निसृजत् किल जीवदेहान्
तास्नोनि भूरहयं हमयानि तथा तिरश्चां जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्धामतामसपदार्थविधानदूर्नः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु ते नियुज्यमानाः तत्पादभक्तिरसिका जगृर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि चहा विरिञ्चेति आदौ रुरोध किल तेन सरुद्रनाम एकादशाफतया च विभिन्नरूपं रुद्रविदाय दयिता वनिताश्च दत्त्वा तावन्त्य दत्त च पदानि भवत्प्रणुन्नः प्राहा प्रजापति विरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृति रुद्रसङ्ग सम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजासृज तपश्चर मङ्गलायेति आचष्टतं कमलभूर्भवदीरितात्मा तस्यात सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराक्रतुमुनिः पुलः पुलस्त्यः अङ्गातजायत भृगुश्च वसिष्ठदक्षो श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकान् विसृजन्नत कर्दमञ्च वाणीं विदाय विधिरङ्ग च सङ्कुलोऽभूत् तद्बोधितैः मुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजानन गणात् चतुराननसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् आप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमत देहमजो विभज्य स्त्रीपुंसभावमभजन्मन् तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिभेदवर्णनन्नाम दशमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीये एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विक्टलोकं प्रपेदिरे मातृतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वरा प्रापुरतीर्थकक्ष्याः भवद्दिदृक्षुन् भवनं विवीक्षन् वास्तौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टयुवान दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ हरिस्मृतिर्नोत्स्थिति नेमतुस्थान् तदे तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्षा खगेश्वरां सार्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदातो सम्भ्रमयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात कृपं न्यगादीः तदीयभृत्यावत काश्यपातौ सुरारिवीर उदितोदितो द्वौ सन्ध्या समुत्पादन कष्टचेष्टौ युवौ च यो लोकस्य यमाभिवान्यो हिरण्यपूर्वकशिक किलैकः परो हिरण्याक्ष इति प्रतीतः उभो भवन्नाथ शेषलोकं वृषा निरुन्दा निजवासनान्दो तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरिः वैरि भवत्प्रियाक्ष्मा सलिले निमज्जा चचार गर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेशयं स्वां भक्तैकदृश्यः सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये एकादशं दशकं समाप्तम्
सनकादीनां वैकुण्ठप्रवेशनं जय विजय शापवर्णं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीये द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोजभव कल्पय भवत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगं व्यचिन्तीत् आहा विभो जलमहं पिबं पुरस्तात् अद्यापि मज्जति महीकमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुटोत्तम समभव शिशकोलरूपी अङ्गुष्ठमात्रपर्व पुरुत्पतितः पुरस्तात् भूयोत्तकुम्भिसदृशः समजृम्भतास्त्वम् अभ्रे तथाविद मुदीक्ष्य भवन्तमुच्चैः विस्मेरितां विधिरगात् सह सूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थं विरिञ्चि चिन्तयति धातरि शैलमात्राः सद्यो भवन् किल जगज्जितघोरघोरं तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तं तत्स्तोत्रार्शुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरगोणः तूर्णप्रदीर्ण जलद परिघूर्ण दक्षिणा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरि तत्त्वम् अन्तर्जलं तदनु सङ्कुल नक्रचक्रं धाम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषण रवेण रसातलस्तान् आकम्पयन् वसुमती मगवेश्वयस्तं दृष्ट्वा तदैत्य हतकेन रसातलन्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपानुकाम विगणय्य सुरारिखेटा संस्राकुरेण वसुधा मददाः सलीलम् अभ्युद्धरन्नत धरां दशनाक्रलग्नमुस्ताङ्कुराङ्कित इव इवादि कपीवरात्मा उद्धूत घोर सलील जलधेरुदञ्चन् क्रीडाहोराह पुरेश्वर पाहि रागात् इति श्रीमन्नारायणीये वराहावतार वर्णनं भूम्युद्धरणा वर्णनं चेति द्वादशकं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षयुद्धवर्णनं यज्ञवराहस्तुतिवर्णनं च हिरण्याक्षं तावद्वरद भवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घारे परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरोचे नन्दन्दनुजमपि निन्दन्तस्तवं बलं समायावि विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपतः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति असन्तं बहुतरैः दुर्रक्तैर्विद्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृधविधौ कदा पाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्गुष्टवियता प्रणालोकौत्सुक्यान्मिलति सुरसङ्गे धृतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मत्ते तस्मिंस्तव खलु गदायां दितिभुवः गदाघातात् भूमौ झटिति पतिताया महः भोः मृदुस्मेरास्यस्त्वं धनुजकुल निर्मूलन चरणं महाचक्रं स्मृत्वा करभुवि दधानोरुचिषे ततः शूलङ्कालप्रतिम ऋषि दैत्ये विसृजति त्वयि छिन्दत्तेन करकलितचक्रं प्रहरणात्
समारुष्टो मुष्ट्या सकलु वितध्वंसां समनतनोत् कलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवचक्रज्योतिष्कणलव पनिपाते विदुते ततो माया चक्रे वितत घनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरं स्वपादाङ्गुष्ठे श्रवणपदद मूले निरवधीः महाकायस्सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिः श्लाघितहतिः तदा त्वामुद्धाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुं त्वयि छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतं चतुर्होतारोङ्घ्रौ सृगपि वदने चोदर इडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसा विभो सोमो वीर्यं वलदगलदेशप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरै मोदितमनाः महीयस्य मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्टं सम्प्राप्तः सुकरस विहारी मधुरिपो निरुन्ध्यारोगान्मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षयुद्धवर्णनं यज्ञवरः स्तुतिवर्णनं चेति त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम् समनस्मृततावकाङ्घ्रियुग्मः समनुपङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुकन्निनाय समये खलु तत्र कर्दमाख्या द्रुहिणच्चाय भवस्तदीयवाच धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलि सरोज पाणिपद्मम् असितोल्लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्धमाय सुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः कपिलं च सुतं समेव पश्चात् स्वगतिं चाप्य नुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवतीरित नारदोपदिष्टः समगात् कर्दममागति प्रतीक्षम् मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्दमासौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दतौ प्रसादम् स पुनस्त्वदुपासन प्रभावात् कामकृते कृते विमाने वनिता कुलसुङ्कुलो नवात्मा व्यवहरद्देवपते इषु देवहूत्या शतवर्षमतव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयान समुद्यतोऽपि कान्ताहितकृतजननोत्सुको व्यनवासीः न्यवासीत् निजभर्तृगिरा भवन्निषेवा निरताय देवहूत्यां कपिलस्त्वयमजायथा जनानां प्रतयिष्यन् परमात्मतत्त्वविद्याम् वनमेषु कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्ये कपिलात्मकवायुमन्दिरेश त्वरितं तं परिपाहि मां गतौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणे पञ्चादशं दशकं कपिलोपदेशं मतिरिह गुणसक्ता बन्धुकृत्येष सक्तात् समृतकृदुपुरुन्दे भक्तियोगस्तु शक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतरुनिति त्वं देवहूत्यै न्यगादीः प्रकृति महदहङ्काराश्च मत्राश्च भूतान्यपि पृथदपि दशाक्षि पूरुष पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्याः
कपिलतनुरितित्वं देवहूत्यैर्यगाधीः प्रकृतिगतगुणौघैर्नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतरुरितित्वं देवहूत्यैर्यगाधीः विमलमतिरुपातैरासानाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितरितमालं शीलयेतानुवेलं कपिलतनुरितित्वं देवहूत्यै नगाधीः मम गुणगणलीला करणनैकीर्तनाद्यैः मैसुरसरि दोगप्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरितित्वं देवहूत्यै नगाधीः अह बहुलिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपृष्णन् स्त्रीजितो बाललाली विशति हि गृहसक्तो यातनां मय्य भक्तः कपिलतनुरिति त्वं देवहूत्यै नगाधीः युवति जठर किन्नो जातबोधोप्यकाण्डै बोधः पीडयो लङ्घ्य बाल्यं पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै नगाधीः पितृसृणगणयाजी धार्मिको यो गृहस्थः स च निपतितकाले दक्षिणाद्वोपगामी मयि निहितकमकामं कर्म तूदक्पतार्थं कपिलतनुरिति त्वं देवहूत्यै नगाधीः इति सुविदितवेद्यां देवहे देवहूतिं कृतनीतिमनुगृह्य त्वं गतो योगिसङ्गैः विमलमतिरतासो भक्तियोगेन मुक्ता त्वमिति जनहितार्थं वर्तते प्रागुदीच्यां परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयनिविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढत्वं तद्विधूयान्मयान्मे गुरुपवनपुरेशात् त्वय्यमुपादत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशं नाम पञ्चादशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् षोडशं दशकं नरनारायणावतारणं दक्षयागवर्णनं च दक्षो विरिञ्च तनयोत्थमनोस्तनुजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वदाञ्च स्वाहं हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुशिवे भवन्तं नारायणं नरसकं महितानुभावं यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्को पुष्पोत्करान् प्रवृषुर्नुनुः गाः दैत्यं सहस्रकवचं कवचैः परीतं सहस्रवत्सर तपःसमराभिलव्यैः पर्याय निर्मित तपःसमरो भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मम् त्वं भ्रातृमान् बदरिकाश्रममध्यवासीः शक्रोत्तते तमा समतपोबलात् निस्सहात्मा दिव्यांगना परिवृतं प्रजिगाय मारम् कामो वसन्तमलया नीलबन्धुशाली कान्ता कटाक्षविशिखैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयात जगदे मृदुहासभाजा विद्यालमङ्गज वसन्त सुराङ्गनावो मन्मानसं द्विहजुषाद्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतां मतैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्वासिका परिलकिल मोहमापुः तत्तां त्वया च जगृस्तपयैव सर्वासि गर्भशमनीं पुनरुर्वशीं त्वाम् दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् तत्त्वोदिको वरद कृष्णतनुस्त्वमेव दक्षस्तु दातर किल लालनया रजोन्दः नात्यद्रुतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्दस भवत्तनमेव शर्मं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् कृद्देशमर्दितमकस्तु शीर्षः देवप्रसादितः राधतलब्धजीवः तत्पूरितक्रतुवर पुनरापशान्तिं सत्त्वं प्रशान्तिकर पाहि मरुत्पुरेश
इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं सम्पूर्णं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीये सप्तदशं दशकं ध्रुवचरित्रवर्णनम्। उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा। अन्यासु निरतिर्भर्तरता रणादृता सा त्वामेव नित्यमगतिः शरणं गताभूत्। अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनेति सुतोधिरोक्षन्। आशिक्षिपे किल शिशुः सुतरां सुहृत्य दुस्सन्त्यजा खलु भवद्विमुखैरसूया। तन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनियतः सगतो निजाम्भाम्। स्वापि स्वकर्मगति सन्तरणाय पुंसां तत्पादमेव शरणं शिशवे शशंस। आकर्ण्यशोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः। सन्दृष्ट नारद निवेदित मन्त्रमार्गः स्वामारराध तपसा मधुकाननन्ते। ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिशान्तित चित्तवृत्तो बालस्त्वदर्पितमनः क्रतुवर्धितेन निन्ये कठोर तपसा किल पञ्चमासा। तावत् तपोबल निरुत्ससिते दिगन्ते देवार्तितस्त्वमदयत् करुणार्द्रचेताः। त्वद्रूप चित्र सनिलीन मते पुरस्तात् आविर्भभूवित विभो गरुडाधिरूढः। तद्दर्शन प्रमद भारतरङ्गितं दृग्भ्यां निमग्नमिव रूपरसायने ते। तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टमानसिधरेण तथा दरेण तावद्विबोध विमलं प्रणुवन्तमेन आभाषतास्तमवगम्य तदीयभावम्। राज्यं चिरं समनुभूय भजस्वमो यः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम्। इत्योजितैगते नृपनन्दनोऽसौ आनन्दिता किल जनो नगरीमुपेतः। ते मे चिरं भवदनुग्रह पूर्णकामः ताते गते च वनमातृतराज्यभारः। यक्षेण देवनियते पुनरुत्तमेऽस्मिन् यक्षैः समुद्युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्न हृदया धनुदादुपेतात्। तद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीत विमानयातः। मात्रा समं ध्रुवपदे मुदितो यमास्ते एवं सबृत्य जनपालनलोदधीस्त्वं पातालयाधिपं निरुन्धि ममामयोघान्। इति श्रीमन्नारायणीये ध्रुवचरित्रवर्णनं नाम सप्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् अष्टादशदशकं ऋतुचरित्रवर्णनम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य विजनिसुतः सवेन नाम। तद्धोषव्यतिता मतिः सराजवर्यः तत्पादे निहितमना वनङ्गतोऽभूत्। पापोऽपि क्षितितला पालनाय वेनः पापोदयैरुपनयितः कठोरवीर्यः। सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरोऽसीत्। सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्कश्चनेति तन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायि वेनः। तन्नाशात् कलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्तागे परिमतिता दथोरुदण्डात् दोर्दण्डे परिमतिते त्वमाविरासीः। विख्यातपृथुरिते तापसोपदीक्षदिष्टैः सोत्ताद्यै परिणुत भावि भूरिवीर्यः। हीनार्त्या कबलिता सम्पदं धरित्रीम् आक्रान्तं निजधनुषा समापकाशी। भूयस्तां निजकुलमुख्यवत्समुक्तैः देवाद्यैः समुचित चारुभाजनेषु। अन्नाद्यन्नभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहस्तम् आत्मानं यजति मुखैस्तगिति दामन् आरब्धे शततममा वाजिमेधमयागे
स्पर्धालुशतमखयेत्य नीचवेषः कृत्वा शन्तवतनयात् पराजितोऽभूत्। देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नन्तं मुनिवन्वर मण्डले जुहोष वृन्दाने कमलभवे क्रतुः समाप्तौ साक्षात् त्वं मधुरिपमक्षता स्वयं स्वं तद्दत्तवरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देवः सन्त्रस्तं मुनिनिवहं विनीता निहितानि शंसन् अक्षिष्ठः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमघमो वनान्तसेवि तत्तादृक्पृथुवपुरीश सत्वरं मे रोगं गं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये पृथ्वीवर्णचरित्रवर्णनं नाम अष्टादशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीये एकोनविंशतितमं दशकं प्राचेतस कथानुवर्णनं पृतोऽस्तु नप्ता पृथुकर्म पृथुधर्मकर्मठ प्राचीरबर्हिर्युतौ शतद्रुतौ प्राचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः शुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तटे तत्तटे सरोवरं सन्दृदुषुर्मनोहरं तदा भवत्तीर्थमिदं समागतः भवौ भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरप्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तस्तमे जलान्तरे भवन्तमासे विशतामयुक्तं समाः भवः सुखास्वादरसादमिष्ट्रियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषा मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृह पितापि तेषां गृहयातनार्थ प्रदर्शितात्मा भवदात्मताययो कृपाबलेनैव पुरप्रचेतसां प्रकाशमागा प्रतयेन्द्र वाहनः विराजिचक्रादिवरायुधांशिभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसां तावदयाचितामपि त्वमेव कारुण्यभराध्वरानदाः भवद्विचिन्तापि शिवाय देव्यान् भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तया रुमत्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यथेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तुरान् कृदा दहन्तो द्रुहिणेन वारिताः रुमश्च दत्ता तनयामवाप्यताम् तदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धधिया अवापुरानन्दपदं तथा विदः त्वमीशवातालय पाहि माम् इति श्रीमन्नारायणीये प्राचेतकथानुवर्णनं नाम एकोनविंशतितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीये विंशतितमं दशकं वृषभयोगीश्वरचरितवर्णनं प्रियव्रतस्य प्रियपुत्रभूतादाग्निद्रराजा दुतितो हिनाभिः त्वां दृष्टवानिष्टदमिष्टमध्ये तवैव तुष्टैः कृतयज्ञकर्म अभीष्टतस्तत्र मुनीश्वरैस्तं राज्ञा सतुल्यं सुतत सुतमर्थमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदताभर्षि विश्वमूर्ते आलोक सामान्य गुण प्रभाव प्रभाविताशेष जन प्रमोदः त्वयि त्रिलोके भृतिराज्य भारं निधाय नाभिः सह मेरुदेव्याः तपोवनं प्राप्य भवन्निषेवि गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्षद कृतादमर्षात् ववर्षनास्मिन् न जना भवर्षे यदा तदा तन्निजयोगशक्त्या स्ववर्षमेव मेनद्वदादस्
स्ववर्षमेन व्यददा स्ववर्षं जितेन्द्र दत्तां कमनीं जयन्तीम् अतोद्वहन्नात्मरथाशयोऽपि अजीजनस्तत्र शतन्तनुजान् येषां क्षितीशो भरतोऽग्रजन्म न वा भवन् योगिवरा न वान्ये त्वपालयन् भारतवर्षखण्डान् सैकाल्पशीतिस्तव शेषपुत्राः तपोबलाद्भूरसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्र मध्ये विरक्तिभक्तन्वितमक्ति मुक्तिमार्गम् स्वयंगतः परमहंसवृत्तिम् अदा जडोन्मत्त पिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्ना महीमहीना आत्मा रसाभिलीनः क्षयवृतङ्गो मृगकाकचर्यं चिरञ्चरन्नाप्य परं स्वरूपम् दवावृताङ्कुटकाचले त्वं तपा तापान् ममाप कुरुवाथ नाथ इति श्रीमन्नारायणीये वृषभयोगीश्वर चरितवर्णनं नाम विंशतितमं दशकं सम्पूर्णं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीये एकोनविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम् मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्र भाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानं सङ्कर्षमाणात्मकमधीश्वर संशये त्वाम् भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवायशेषतनुं भवन्तं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदं नरिहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनिकेतुमाले लीला विशेष ललितस्मिता शोभनाङ्गम् लक्ष्म्या प्रजापति पतिसुतैश्च निषेव्यमाणम् तस्या प्रियाय तुतकाम तनुं भवन्ते तनुं भजे त्वां रम्ये हुदीचि खलु रम्यकनां निवर्षे तद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सल मम स्तरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तं वर्षे हिरण्मय समाहयमोत्तराहम् आसीनमत्रिधृतिकर्मठखामठाङ्गं संसेविते पितृगणप्रवरोर्यमायं तं तां भजामि भगवन् च परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रगृष्टघनपृष्ठगरिष्ठवर्ष्मा सम्पाहि विघ्ननुते यज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मक परिप्लसन् परिपाहि विष्णो श्रीनारदेन सह भारत खण्डमुख्यैः त्वां साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्प्यकालमिह साधु जनाभिरक्षी नारायणो नरिसखः परिपाहि भूमन् प्लाक्षेर्करूपमयि शाल्मल इन्दुरूपं लक्षे दीपे भजन्ति कुशनां निवह्निरूपं क्रोञ्चेम्बुरूपमथ वायुमयं च शाके ताम्रूमरूपमयि पुष्करनाम्नि लोकाः सर्वे ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्वभयवेषभिकल्प्यमानैः त्वं शिंशुमार वपुषा महतामुपास्यः सन्ध्यारुन्धे नरकं मम सा सिन्धुशायिन् पातालमूलभुवि शेषतनुं भवन्तं लोलैककुण्डल विराजि सहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीये द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्
अजामिलो नाम महिस्सुरः पुराचरन् विभो धर्मपतान् गृहाश्रमी गुरुर्गिरा काननमेत्य दृष्टवान् सदृष्टिशीलां कुलटां मदाकुलां सतः प्रशान्तोऽपि तदा हृताशयः सधर्ममुत्सृज्य तया समारमन् अधर्मकारे दशमे भवन् पुनः ददौ भवन्नाम युते सुते रतिम् समृत्तिकाले यमराज किङ्करां भयङ्करां त्रिनभिलक्षयान् भिया पुरामनाक्त स्मृतिवासना बलात् जुहाव नारायण नामकं सुतम् दुराशयस्यापि तदा त्वनिर्गतत्वदीय नामाक्षरमात्र वैभवात् पुरोऽभिपेतुर्भवदीय पार्षदाः चतुर्भुजा पीतपटा मनोरमाः अमुञ्च सम्भाष्य विकर्षतो भटान् विमुञ्चतेत्या दुर्बलादमि निवारितास्ते च भवज्जनैस्तदा तदीय पापं निखलन् न्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो तत्पुरुषा भभाशिरे श्रुतिस्मृतिभ्यां विहिता प्रतादयः पुनन्ति पापन्न लुनन्ति वासनाम् अनन्तसेवा तु विकृतिद्वयीम् इति प्रभो तत्पुरुषा भभाशिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रही नाम भयाकुलो हरेः इति प्रभो तत्पुरुषा बभाशिरे नृणाम बुद्ध्यापि मुकुन्द कीर्तनं दह दहत्यपोग मही मास्य तादृशः यथाग्निरेदांसि यतोदशदं गदा इति प्रभो तत्पुरुषा भभाशिरे इति रीतैर्याम्य भटैरपासृते भवत्पटानां च गणे तिरोहिते भवस्मृतिं कञ्चन कालमाचरन् भवत्पदं प्राप्य भवत्पटैरसौ सकिङ्करावेदन शङ्कितो यमः तदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयवृत्तान शिशिक्षदुच्चकैः सदैव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीये त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतोपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः तत्सेवनं व्यदितसर्गविवृद्धिकामः आविर्बभूवित तदा लसदष्टबाहुः तस्मै वरन्दति तताञ्च वधूमसिग्नीं तस्यात्मजास्त्वमुदयुत मीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्तु ऋषिरनुग्रहमेव मेने षष्ट्याततो धृतिविसृजतः किलौघान् दौहित्रसूनुरततस्य स विश्वरूपः तस्तोत्रवर्मित मजापयदिन्द्रमाजो देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षोरसेन विषयेऽखिल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावात् लब्ध्वैकपुत्रमत तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव मायया सौ तं नारदस्तु सममङ्गिरस तं नारदस्तु मम सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्शन विदुरपतिं न्ययुङ्क्ता स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्धा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहि सप्तराते लब्धाप्यकुण्ठमतिरन्वभजत्वन्तं तस्मै मृणालधवलेन सहस्रशेषारूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोददाता तद्भक्तमौलिरतसोऽपि च लक्षलक्षं वश्माणि अशुलमना भुवनेषु कामं सङ्गापयन् गुणगणन् तव सुन्दरीभिः सङ्गातिरेकरहितो दलितं चचारः अत्यन्तसङ्गविलयाय भवत्प्रणन्नः नूनं स्वरूप्य गिरिमाप्य महः समाजे निश्शङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं पर्यसन्नु मयाभिषेपे निस्सम्भ्रमस्त्वयमयाचित शापमोक्षः वृत्तासुरत्वमुपगम्य सुरेन्द्रयोधिः भक्त्यात्मतत्त्वकथनैः समरे विचिन्त्रम् शत्रोरपि भ्रमयमपास्य कतः पदन्ते
तस्यैवनेन दितिरिन्द्रमधोऽद्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेपे दुष्टाशयेऽपि शुभदैव दभवन्निषेव तत्तादृशत्वमव मां पवनालयेश इति श्रीमन्नारायणीये दक्षाचरितं चित्रकेतोपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।